वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः प्रथमं स्वागतं व्याहरामि। अहं SLP आञ्जनेय शर्मा। अहम् इदानीं यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषाम् अध्यापयामि। परन्तु अत्र प्रथमतः अवधातव्यम्, इयं परिभाषा परिभाषेन्दुशेखरे एव अतीव सुदीर्घा वर्तते, विस्तृता वर्तते, विषयः महान् वर्तते इति कृत्वा अत्र पाठद्वयं कल्पितं। तत्र प्रथमो भागः द्वितीयो भागः इति। इदानीं प्रथमभागम् अध्यापयामि, द्वितीयभागं तु अनन्तरपाठे अध्यापयामि। तत्र पाठ्यस्य मुख्याः अंशाः प्रथमतः सूच्यन्ते। तत्र परिभाषायाः अवतरणिकाग्रन्थविचारः, अनन्तरं परिभाषार्थः, अनन्तरं लक्ष्ये समन्वयः, प्रणिधारयतीत्यादौ अतिप्रसक्तिवारणम्, अस्याः परिभाषायाः आनेमुक् इति सूत्रेण अनित्यत्वज्ञापनं, तत्फलानि, एवं आनेमुक् इत्यनेन वर्णग्रहणे अस्याः अप्रवृत्तिः इति कल्पना नोचिता इत्यादयः अंशाः प्रधानतया वर्तन्ते। सन्दर्भानुसारेण अन्येपि केचन विषयाः तत्र अध्याप्यन्ते, परामृश्यन्ते च। तत्र अवतरणिकाग्रन्थविचारः। तत्र प्रणिधापयति इत्यत्र दापेः घुत्वं न स्यात्, तेन नेः नत्वञ्च न स्यात् इति आशंका कृता। तादृशशंका समाधानपरतया इयं परिभाषा अवतारिता। तत्र एतद् ज्ञानार्थं घुत्वं नाम किं, नत्वं केन सूत्रेण प्राप्नोति। इदानीं प्रणिधापयति इत्यत्र प्रणिधापयति इत्यस्य प्रक्रिया, निष्पत्तिः कथम् इति पूर्वम् अस्माभिः किञ्चित् परिशीलनीयम्। प्रथमतः प्रणिधापयति इति प्रक्रिया प्रदर्शनात् प्राक् तानि सूत्राणि एकवारं स्मारयामि। तत्र दाधाघ्वदाप् इति एकं सूत्रम्। इदं सूत्रं घुसंज्ञा विधायकं। दारूपाः धारूपाश्च धातवः घुसंज्ञकाः भवन्ति। डुदाई दाने दा, डुधाई धारणपोषणयोः धा, एवं दा धा रूपाः धातवः ये वर्तन्ते तेषां घुसंज्ञा घु इति संज्ञा भवति। घुसंज्ञायां जातायां क्वचित् अन्यत्र प्रयोजनानि वर्तन्ते। इदानीं दत्तम् इत्यत्र दा धातोः तप्रत्यये दाता इति स्थिते दो दद्घोः इति सूत्रेण घुसंज्ञकस्य दत् आदेशो भवति, दत्तम् इति रूपं भवति। एवं धा धातोः हि आदेशो भवति, हितम् इति भवति। एवं घुमास्था गापा जहाति सांभलि इति सूत्रेण क्वचित् ईकारादेशः इत्यादीनि बहूनि प्रयोजनानि घुसंज्ञायाः वर्तन्ते। प्रकृते इदानीं घुसंज्ञा नाम का, घुत्वं घुसंज्ञा किम् इति अस्माभिः सामान्यतः ज्ञातम्। अनन्तरं एतादृश घुसंज्ञकधातौ परे उपसर्गस्थान्निमित्तात् परस्य नेः नस्य, नि इति उपसर्गस्थ नकारस्य, नेर्गद नद पद घुमास्यति हन्ति याति वाति द्राति प्साति वपति वहति
शाम्यति चिनोति देग्धिषु च इति सूत्रेण प्रनिदापयति इत्यादौ अथवा प्रणिददाति इत्यादौ ददाति इत्यत्र दा धातुः घुसंज्ञकः वर्तते खलु। घुसंज्ञकधातोः परत्वात् प्र इति उपसर्गात् परस्य उपसर्गस्थ रेफात् परस्य नेः नस्य णत्वं भवति प्रणिददाति इत्यादीनि भवन्ति। तथा च णत्वविधायकसूत्रं नेर्गदनदपद इति तस्य उदाहरणं प्रणिददाति इत्यादि। इदं घुसंज्ञायाः फलं नेर्गदनद पद घु मास्यति इत्यत्र घु इति पदेन दा धा रूप धातूनाम् उपस्थितिर्भवति। तथा च दारूपे धारूपे च धातौ परे णत्वं भवति इति सिद्धम्। इदानीम् एवं पूर्वं ज्ञातमिति कृत्वा इदानीम् आशंका क्रियते प्रणिदापयति इत्यत्र दाप् इत्यस्य घुत्वं न स्यात्। घुत्वम् इति वा घुसंज्ञा इति वा समानार्थकमेव, तत्र भेदो नास्ति। घुत्वं न स्यात्, तेन नि इत्युपसर्गे नकारस्य णत्वं न स्यात् इति। इदानीम् अस्य प्रक्रियां पश्यामः। प्रानि इत्युपसर्गद्वयपूर्वकात् दा धातोः निच् प्रत्यये अर्ति ह्री ब्लीरि क्नूयि क्ष्मायातां पुङ्णौ इति सूत्रेण दा इति आदन्तधातोः पुगागमे प्रनिदाप् इ प्रनिदापि इति जाते अनन्तरं लटि तिपि शपि धातोः नियन्त धातोः गुणे अयादेशे प्रनिदापयति इति जाते। अत्र वस्तुतः नेर्गदनद दाप् इत्यस्य घुसंज्ञा अस्ति इति कृत्वा चिन्तयामः। घुसंज्ञायां घुसंज्ञकधातोः परत्वात् नेः नस्य णत्वे कृते प्रणिदापयति इति रूपं भवति इति स्थितिः। परन्तु इदानीं दाप् इत्यस्य घुसंज्ञा न भवति। यतः दारूपाः धारूपा एव धातवः घुसंज्ञका भवन्ति इति सूत्रं वदति दादाघ्वदाप् इति। परन्तु इदानीं दारूप यदा पुगागमः कृतः दाप् इति जातः तत्र दारूपत्वाभावात् घुसंज्ञा न भवति। घुसंज्ञा नास्ति चेत् णत्वमपि न भवति इति शङ्का। भो तथा मास्तु, तत्र पूर्वं पुगागमात् परागेव दा इति रूपं यदा वर्तते तदा दा इत्यस्य दादाघ्वदाप् इति सूत्रेण घुसंज्ञा क्रियताम्। अनन्तरं पुगागमानन्तरं पूर्वं कृतस्य घुत्वस्य स्मरणेन घुसंज्ञकधातोः परत्वम् अस्ति इति कृत्वा णत्वं क्रियताम्। तत्तु कुतो न भवति इति शङ्का। तत्र समाधानम् एवं वक्तुं शक्यते। पूर्वं पुगागमात् पूर्वं घुसंज्ञा भवतु नाम, परन्तु पुगागमानन्तरम् आगम समवधाने आगम विशिष्टस्यैव अर्थवत्वम् आगमरहितस्य अर्थवत्वं नास्ति इति शास्त्रसिद्धान्तः। तथा सति दाप् इत्यस्यैव अर्थवत्वमस्ति। पुगागमसन्निधौ दा इत्ययं भागः निरर्थकः। घुसंज्ञक धातुनिरूपित उपसर्गत्ववान् यः शब्दः तत्र विद्यमानाभ्यां रेफा षकाराभ्यां परस्य नेर्नस्य णत्वं भवति इत्यर्थः। इदानीं दानिरूपित उपसर्गत्वं तत्र नास्ति। दा इत्यस्य क्रियावाचकत्वस्यैव अभावात् तन्निरूपित उपसर्गत्वं प्रानीत्यनयोः नास्ति। दाप् निरूपित उपसर्गत्वमेव अस्ति।
दाप् इत्यस्य तु इदानीं घुसंज्ञा नास्ति दारूपत्वाभावात्। अतः पूर्वं विद्यमानं स्मृत्वा इदानीं नत्वं कर्तुं शक्यते इति न वक्तुं शक्यते। अतश्च इदानीं घुत्वा दाप् इत्यस्य घुत्वा अभावात् नेर्गदनदपद इत्यादि सूत्रेण अत्र नत्वं न स्यात्, न प्राप्नोति। परन्तु नत्वम् इष्टं, तत् कथं भवति, तत्र इष्टस्य साधनं कथम् इति शङ्का। एतत् शङ्का समाधानाय परिभाषेन्दुशेखरे अवतारिता इयं परिभाषा यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति। इदानीं तस्याः परिभाषायाः अर्थं पश्यामः। यदागमाः इत्यत्र यदुद्देश्यकाः आगमाः यदागमाः इति मध्यमपदोऽपि समासः स्वीकर्तुं शक्यते। तथा च यदुद्देश्यकाः आगमाः यमुद्दिश्य आगमाः विहिताः इति अर्थः फलति। अथवा यस्य आगमाः यदागमाः इति सम्बन्धसामान्ये षष्ठीं कृत्वा अथवा सम्बन्धसामान्य षष्ठ्यन्तस्य आगमशब्देन समासं कृत्वा यदागमाः इति शब्दः प्रथमतः निष्पाद्यते। सम्बन्धसामान्यस्य परिशीलने उद्देश्य विधेय भाव संबंधपरतया पर्यवसानं भवति। तथापि यदुद्दिश्य यमुद्दिश्य आगमाः विहिताः इति अर्थः सम्पादयितुं शक्यते। एवं द्वेधापि व्याख्यानेषु दृश्यते यदागमाः इत्यस्य विवरणम्। इदानीं तद्गुणीभूताः तस्य गुणी यदा तद्गुणीभूताः तस्य अवयविनः आगमिनः। इदानीम् आगमः इत्युक्ते यम् उद्दिश्य आगमः अवयवत्वेन विहितः सः आगमी इत्युच्यते। तस्य अवयवतया विहितस्तु आगमः। तथा च तद्गुणीभूतः तस्य आगमिनः गुणीभूतः। गुणः नाम इदानीम् अवयवः इत्यर्थः। गुणीभूतः अवयवत्वेन संजातः शास्त्रेण विहितः। तद्ग्रहणेन इत्यत्र ग्रहण इति कर्तरि युडन्तः शब्दः ग्राहकः इति तस्य अर्थः। तद्ग्राहकेन शब्देन गृह्यन्ते बोध्यन्ते इत्यर्थः। इदानीं तत्र यस्मात् कारणात् तस्मात् कारणात् इत्यादि पदानि अपेक्षितानि पदानि अत्र अध्याहर्तव्यानि। ततश्च यमुद्दिश्य यः आगमः विहितः सः यस्मात् कारणात् आगमिनः अवयवत्वेन बोधितः तेन आद्यन्तौ टकितौ मिदचोन्त्यात् परः इत्यादि शास्त्रैः अवयवत्वेन बोधितः। अतः सः आगम विशिष्टः तद्ग्रहणेन तद्बोधक शब्देन आगमी बोधक शब्देन गृह्यते बोध्यते। यमुद्दिश्य आगमो विहितः सः आगमः यस्मात् कारणात् आद्यन्तौ टकितौ इत्यादि शास्त्रैः तदवयवत्वेन आगम्यवयवत्वेन बोधितः। अतः आगम विशिष्टः आगमी बोधक शब्देन गृह्यते बोध्यते इति परिभाषायाः अर्थः फलति। इदानीं तत्र अवयवत्वेन विहितः इत्युक्ते यदा पुक् आगमः ङमुट् आगमः एते ङमुट् इत्यादयः टितः आगमाः पुक् इत्यादि कितः आद्यन्तौ टकितौ टित् कितौ यस्य उक्तौ
तस्य तौ आद्यन्तावयवौ स्तः इति परिभाषया आद्यवयव टित् आद्यवयवत्वेन भवति कित् अन्तावयवत्वेन भवति इति परिभाषा तादृश परिभाषया बोधितः खलु। एवमेव मिदचोन्त्यात् परः इत्याद्यपि। अतः यमुद्दिश्य यः आगमो विहितः सः आगमः यस्मात् कारणात् आद्यन्तौ टकितौ इत्यादि शास्त्रैः आगम्यवयवत्वेन बोधितः। अतः आगम विशिष्टः शब्दः तद्बोधक शब्देन आगम प्राग्वर्ति बोधक शब्देन आगमि बोधक शब्देन गृह्यते बोध्यते इति परिभाषार्थः भवति। इदानीं स्पष्टप्रतिपत्तये पुनः पुनः द्विवारं त्रिवारं च एतदर्थमेव तत्र उक्तं, तत्र अन्यथा मा भावयन्तु इति सूचयामि। ततश्च इदानीम् आगमविशिष्टः आगमिबोधक शब्देन बोध्यते इति शब्दतः एवं ज्ञायते, परन्तु तत्र अभिप्रायः कः इत्युक्ते आगमविशिष्टे आगमप्राग्वर्तिधर्माः अतिदिश्यन्ते इति एवं आदिदेशिकी परिभाषा। आगमप्राग्वर्ति धर्माणाम् आगमविशिष्टे अतिदेशः क्रियते अनया परिभाषया। तथा च इदानीं प्रकृते अवतरणिकास्थ शङ्काविषयीभूते उदाहरणे पश्यामः। तत्र दोषः इदानीं गच्छति वा तिष्ठति वा इति। इदानीं प्रनिदाप् इति इति दशायां पुगागमोत्तरं दारूपत्वं नास्ति, यतः घुसंज्ञा नास्ति इति अस्माभिः शङ्का कृता। परन्तु इदानीं परिभाषा अनन्तरम् इदानीं पश्यामः। यम् उद्दिश्य आगमः विहितः पुगागमः, दा इति धातुम् उद्दिश्य पुगागमः विहितः। सः पुगागमः आद्यन्तौ टकितौ इति परिभाषया तदवयवत्वेन अन्तावयवत्वेन बोधितः। अतः आगमविशिष्टशब्दः दाप् इति पुगागमविशिष्टशब्दः तद्बोधकशब्देन आगम प्राग्वर्ति शब्दः आगमिबोधकशब्दः दा इति शब्दः तेन दाप् शब्दोपि गृह्यते। दा शब्देन दाप् शब्दोपि गृह्यते बोध्यते। इत्युक्ते दाप् इत्यस्मिन् आगमविशिष्टे आगम प्राग्वर्ति शब्दनिष्ठधर्माः घुत्वं घुसंज्ञा इत्यादयः अत्रापि आगमविशिष्टेपि अतिदिश्यन्ते। एवम् अतिदेशात् इदानीं दाप् इत्यस्मिन्नपि घुसंज्ञा भवति। ततश्च घुसंज्ञकधातुपरत्वात् प्राणिदापयति इत्यत्रापि नेर्गद नद पद घुमास्यति हन्ति याति वाति द्राति प्साति वपति वहति शाम्यति चिनोति दीर्घिषु च इति सूत्रेण नत्वं निस्सन्देहं प्रवर्तते एव, तथा च कोऽपि दोषः नास्ति इति इदानीं प्रकृतलक्ष्यसमन्वयः कृतः। इदानीं यदागम परिभाषायां यदागमाः इत्यस्य यदुद्देश्यकः आगमः इति मध्यमपदलोपि समासः कृतः, अथवा सम्बन्धसामान्यषष्ठी स्वीकृत्य उद्देश्यविधेयभावसम्बन्धपरतया पर्यवसानं वा कृतं। तस्य किं फलं? सम्बन्धसामान्ये षष्ठी तथैव भवतु, किमर्थं तस्य उद्देश्यविधेयभावसम्बन्धपरतया यदागमाः इत्यस्य विवरणं दत्तम् इति शङ्का वर्तते। तत्र प्रनिदारयति इत्यत्र घुसंज्ञावारणं फलं, घुसंज्ञावारणं तेन नत्ववारणं च फलं भवति। तत् कथम् इत्युक्ते प्रथमतः प्रानि इत्युपसर्गपूर्वकात् उपसर्गद्वयपूर्वकात्
परा नि इत्युपसर्गद्वयपूर्वकात् द्रु धातोः णिचि अचोयिणिति इति सूत्रेण वृद्धौ द्रु इत्यत्र ऋकारस्य वृद्धिः भवति आकारः। सः यदा ऋकारस्य स्थाने आकारः वृद्धिः जायते तदा उरण्ड्रपरः इति सूत्रेण रेफविशिष्टतया आगच्छति आकारः। ततश्च दार् इति भवति। इत्युक्ते ऋकारस्य स्थाने वृद्धिः नाम आर् आदेशः इति सामान्यतः उच्यते। तस्य विश्लेषणं कथम् इत्युक्ते ऋकारस्य स्थाने वृद्धिः आकारः भवति। यतोहि वृद्धिसंज्ञकेषु वृद्धिरादय इत्यत्र आकार एव वर्तते, परन्तु रुवर्णस्य स्थाने जायमानः अण् रपरस्सन् प्रवर्तते इति उरण्ड्रपरः सूत्रेण बोधनात् रेफपरतया रेफपरावयवकतया प्रवर्तते। प्रणिदार् इ अनन्तरं लट् लटि तिपि शेपि कार्येषु तिङन्तकार्येषु कृतेषु प्रनिदारयति इति रूपं भवति। इदानीं यदुद्दिश्य आगमाः यमुद्दिश्य यः आगमः विहितः इति विशिष्य सम्बन्धस्य अस्वीकारे इदानीं रेफागमः आकारस्य रेफः आगमो जातः। प्रणिदार् इत्यत्र रेफः दा उद्दिश्य रेफागमः न कृतः। पूर्वं दाप् प्रणिदापयति इत्यत्र दा उद्दिश्य यथा पुगागमः विहितः तथा अत्र दा उद्दिश्य रेफागमः न विहितः, किन्तु द्रु शब्दातौ विद्यमान ऋकारस्य स्थाने जायमान आकारम् उद्दिश्य रेफागमः विहितः। इदानीं तत्र विशेष सम्बन्धविशेष अस्वीकारे केवलं यत्सम्बन्धी आगमः इति एवं स्वीकारे अत्र आगमः रेफागमः अपि परम्परया दासम्बन्धी भवति। कथम् इत्युक्ते अवयवावयवः समुदायावयवः। द्रु धातोः अवयवः इदानीम् आकारः, तस्य अवयवः रेफः। अवयव अवयवः समुदायस्य अवयवो भवति। ततश्च दा इत्यस्य अपि अवयव एव भवति इति कृत्वा दार् इत्यस्यापि घुसंज्ञायां नेर्गदा नदयेत्यादिना नीत्यस्य णत्वम् अनिष्टं स्यात्। अतः तद्वारणाय यमुद्दिश्य आगमो विहितः इति सम्बन्धविशेषः अत्र परिभाषार्थे स्वीकृतः। परन्तु अत्र दा रूपम् उद्दिश्य रेफागमः न विहित इति कृत्वा दार् इत्यस्य दाशब्देन ग्रहणं न भवति। दा वृत्ति घुत्वं दार् इत्यस्मिन् न अतिदिश्यते। अतः अत्र घुसंज्ञा न भवति, णत्वमपि न भवति इति तस्य यदागमाः इत्यत्र यदागमाः इत्यत्र सम्बन्धविशेषस्वीकारस्य प्रणिदारयति इत्यत्र घुत्ववारणं णत्ववारणं च फलम् इति एकः विशेषः अस्माभिः ग्राह्यः। अनन्तरम् इयं परिभाषा आनेमुक् इति सूत्रेण मुग्विधानात् अनित्या इति ज्ञायते। इदानीम् एषा परिभाषा अनित्या इत्यपि उच्यते। तत्र पूर्वम् एका शङ्का अस्माभिः शङ्कारूपेण अस्माभिः द्रष्टुं शक्यते कश्चन विषयः। दिदीये इत्यत्र दीङ् धातोः आत्मनेपदिनः लिटि ता प्रत्यये तस्य एषादेशे धातुवर्द्वित्वे दिदी ये इति जाते ए इति स्थिते दीङो युडचि किङ् इति सूत्रेण युडागमे कस्या लिट् स्थानिक एकारस्य युडागमे दिदी ये इति रूपं भवति।
परन्तु यदि यदागमास्तद्गुणीभूताः इति परिभाषा स्वीक्रियते तदा युडागमविशिष्ट एकारे आगमप्राग्वर्तिधर्मः अतिदिश्यते अनया परिभाषया अतिदिश्यते चेत् ये इत्यस्मिन् युडागम विशिष्टे एकारवृत्ति अच्त्वम् अतिदिश्येत अच्त्वम् अतिदिश्यते चेत् इदानीम् एरनेकाचो संयोगपूर्वस्य इति सूत्रेण यणादेशः दिदीये दिद्ये इति वा किमपि अनिष्टं स्यात्। एवं जहार इत्यत्रापि दोषः प्राप्नोति। हृधातोः लिटि तिपि तस्य परस्मैपदानां नलतुसु स्थलथुसणल्वमाः इति सूत्रेण नलादेशे नकारः लकारः च इत्संज्ञकः आ मात्रम् अवशिष्यते। तथा च हृ आ इति स्थिते धातोः द्वित्वे अभ्यासकार्येषु कृतेषु जहृ आ इति स्थिते अचोइडिति इति सूत्रेण उत्तरखण्डे ऋकारस्य वृद्धिर्भवति। तत्र वृद्धौ आकारः भवति ऋकारस्य स्थाने आकारः भवति चेत् रुवर्णस्य स्थाने जायमानः आकाररूप वृद्धिरूप आकारः रुवर्णस्य स्थाने जायमानः वृद्धिरूपः आकारः उरण्ड्रपरः इति सूत्रेण रेफपरतया प्रवर्तते। तथा च जहार आ जहारा इति इष्टरूपं भवति इति स्थितिः। परन्तु जहार आ इत्यत्र अत्र रेफागमः आकारम् उद्दिश्यैव विहितः प्रणिधारयति इत्यत्रैव न अत्र आकारम् उद्दिश्यैव रेफागमः विहितः। अतः आगम प्राग्वर्ति आकारवृत्तिधर्मः आत्वं यदि आर् इत्यस्मिन् अतिदिश्यते प्रकृतपरिभाषया तदा आत औ नलः इति सूत्रेण नलः औकारादेशः स्यात्। यथा पपा औ इत्यत्र पपा आ पपौ इत्यत्र यथा वा आत औ नलः इति सूत्रेण औकारः भवति नलः स्थाने तद्वत् अत्रापि जहारा इत्यत्रापि प्राप्नोति। अतः यदागमपरिभाषाश्रयणे दोषः वर्तते खलु इति शंका। तस्य समाधानं किमित्युक्ते एषा परिभाषा अनित्या अतः अनित्यत्वात् क्वचिन् न प्रवर्तते इति तेन दिदीये जहारा इत्यादौ प्रकृतपरिभाषायाः अप्रवृत्त्या दोषः वार्यते। दिदीये इत्यत्र युड्विशिष्टे एकारवृत्ति अच्त्वं नातिदिश्यते। जहारा इत्यत्र आर् इत्यस्मिन् आवृत्तिधर्मः नातिदिश्यते। अतश्च जहारा दिदीये इति रूपसिद्धिः भवत्येव। परन्तु अनित्यत्वाश्रयणे प्रमाणं किम् इत्युक्ते आने मुक्कु इति सूत्रेण मुग्विधानं तत्र अदन्तस्याङ्गस्य मुमागमः स्यात् आने परे इति अदन्ताङ्गावयवस्य अतः मुगागमो भवति अथवा अङ्गावयवस्य अतः मुमागमो भवति। आने परे आनः नाम शानच् प्रत्ययः। शानच् प्रत्यये शकारस्य चकारस्य च संज्ञायां लोपे आन इत्यवशिष्यते। तथा च पच धातोः लटि तस्य लटशत्रुशान च प्रथमसमानाधिकरणे इति सूत्रेण शानजादेशे आन इति अवशेषे पच् आन इति स्थिते कर्तरिशप् इति सूत्रेण शप्रत्यये पाच आन इति स्थिते अत्र पाच इत्यत्र अंगावयवस्य अतः इत्युक्ते शप्रत्यय संबंधी अकारस्य मुक् आगमः भवति। पचम आन पचमान इति रूपं भवति इति स्थितिः। परन्तु
पचमानः वर्धमानः इत्यादि रूपसिद्ध्यर्थं मुगागमः विहितः परन्तु इदानीं मुगागमे विहितेपि पचम् आन इत्यत्र मुगागम विशिष्टे अकारे प्रकृतपरिभाषया आगमि प्राग्वर्ति अकारवृत्ति धर्मः अक्त्वं यदि अतिदिश्यते तदा अम् इति पचम् इत्यत्र अम् इति अक्त्वेन गृह्यते तथा च अकस्सवर्णे दीर्घः इति सूत्रेण दीर्घे पचानः इति स्यात् पचमानः इति इष्टं न सिद्ध्यति यदि पचानः इत्येव यदि इष्टं तर्हि मुगागमविधानं व्यर्थम् अतश्च एतत् मुगागमविधानं किमर्थं मकारस्य श्रवणार्थं पाणिनिना मुगागमो विहितः परन्तु मुगागमे विहितेपि यदागमपरिभाषया मुं विशिष्टस्य अकारस्य अक्त्वेन ग्रहणे अकस्सवर्णे दीर्घः इति दीर्घे च कृते पचानः इति यदा भवति तदा मुग्विधानं व्यर्थं भवति व्यर्थं सत् यदागमपरिभाषा अनित्या इति ज्ञापयति यदागमपरिभाषायाः अनित्यत्वात् आगमविशिष्टे आगमिधर्म अबोधनात् सवर्णदीर्घाभावे पचमानः इत्यादौ मकारश्रवणं फलं मकारश्रवणार्थं मुगागमविधानं चरितार्थम् अन्यत्र फलं तु दिदीये जहारा इत्यादौ यदागमपरिभाषायाः अप्रवृत्तिः इति तस्य अनित्यत्वाश्रयणस्य फलम् अपि ग्रन्थे सूचितं तथा च इदानीम् आनेमुक् इति सूत्रेण मुग्विधानात् एषा परिभाषा अनित्या तेन दिदीये जहारा इत्यादौ यदागमपरिभाषायाः प्रवृत्तिर्न भवति इति उक्तम् अत्र काचन शङ्का भवति भोः तत्र वर्णस्य वर्णः कथम् अवयवः भवति इदानीं हस्तस्य अङ्गुली पदार्थः अवयवः इति वक्तुं शक्यते शरीरस्य हस्तः अवयवः शिरः अवयवः इत्यादिकं तत्र वृक्षस्य शाखा अवयवः इत्यादिकं तु अस्माभिः प्रत्यक्षतया द्रष्टुं शक्यते तेषां मूर्तपदार्थत्वात् अयं तु वर्णः अमूर्तपदार्थः ते स्वतन्त्रपदार्थाः तस्य अवयविभावः वर्णेषु नैव संभवति एकस्य वर्णस्य अथवा एकस्य शब्दस्य अपरः शब्दः अपरः वर्णो वा अवयवः इति कथं वक्तुं शक्यते यदि तथा वक्तुं न शक्यते तथा च वर्णस्य वर्णान्तरम् अवयवः न भवति इति कृत्वा यदागमपरिभाषा न प्रवर्तते यदागमपरिभाषायाः प्रयोजनमेव नास्ति इति शङ्का तत्र वस्तु समाधानं तु एवं वस्तुतः वर्णस्य वर्णान्तरं शब्दस्य शब्दान्तरम् अवयवः भवति वा न वा इति चिन्ता अन्या तत्र वस्तुतः न भवति चेदपि शास्त्रम् अवयवत्वेन बोधयति एकस्य वर्णस्य वा एकस्य शब्दस्य वा वर्णान्तरं अवयवत्वेन विधत्ते शास्त्रम् आद्यन्तौ टकितौ मिदचोञ्चात्परः इत्यादि अतः वर्णस्य वर्णान्तरं शब्दस्य शब्दान्तरम् अवयवः इति शास्त्रप्रामाण्यात् स्वीकर्तुं शक्यते तदुपरि अपि शङ्का भवेत् अविद्यमानं सर्वथा असंभाविनम् अर्थं शास्त्रमपि कथं बोधयति न हि शिल्पिवरेणापि स्वस्कन्धः आरोढुं शक्यते इत्यादि व्यवहारः वर्तते खलु
इत्यादय एवम् एतादृश न्यायानुसारेण असम्भवी अर्थः कथं शास्त्रेण बोधयितुं शक्यते इत्युक्ते यतः असम्भवी एव अर्थः प्रक्रियानिर्वाहाय शास्त्रेण बोधितः अतः अत्र लक्षणया अस्माभिः अवयवसदृशः इति अर्थः अस्माभिः स्वीकार्यः। ततश्च आद्यन्तौ टकितौ टित्कितौ यस्य उक्तौ तस्य आद्यन्तावयवौ इत्युक्ते आद्यन्तावयव सदृशौ भवतः इति तत्र सूत्रस्य अर्थ पर्यवसानं भवति इति चिन्तनीयं। तथा च वस्तुतः अवयवत्वाभावेपि अवयवत्व आरोपणं कृतम् आद्यन्तौ टक्तौ इत्यादि शास्त्रैः। अतः मुख्यावयवत्वं नास्ति इति न चिन्तनीयं, कल्पित अवयवत्वमादाय शास्त्रप्रक्रिया निर्वाहः भवति। अतः अत्र अवयवत्वव्यवहारः एवं शास्त्रकारैः कल्पितः इति कृत्वा तत्र दोषशङ्का न कार्या इति अन्यः अंशः। अत्र केचन प्राचीनवैयाकरणाः वदन्ति आनेमुकु इति ज्ञापकात् एषा परिभाषा अनित्या इति सामान्यतः एवं अनित्यत्वं कल्प्यते भवद्भिः, तथा न कल्पनीयम्। आनेमुकु इति मुग्विधानात् वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति ज्ञापनीयम्। वर्ण यत्र वर्णम् उद्दिश्य कश्चन आगमः विहितः तत्र आगमविशिष्टे आगमप्राग्वृत्तिधर्माः नातिदिश्यन्ते इति वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति विशेषरूपेणैव अत्र ज्ञापनं कर्तव्यं, न तु सामान्यतः एषा परिभाषा अनित्या इति न। तेनापि इदानीं द्वितीये इत्यत्र एकारस्य युडागमे युड्विशिष्टे एकारे अचित्वं नागच्छति, जहारा इत्यत्र रेफविशिष्टे आकारे आर् इत्यस्मिन् आत्वं नागच्छति, तच्च सर्वं सिद्धमेव भवति इति प्राचीनाः केचित् एवं वर्णयन्ति। परन्तु एवं कल्पनं भाष्यविरुद्धम्। अत्र सामान्यतः एषा परिभाषा अनित्या इति कल्पनमेव उचितं, न तु वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति कल्पनं नोचितम्। एवं कल्पने कृते अनेक भाष्यैः विरोधः भवति। कथमिति चेत् तत्र तास्यनुदात्ते ङिददुपदेशाल्लसार्वधातुकमनुदात्तमन्विङोः इति स्वरविधायकसूत्रं। तत्र बहूनि वाक्यानि सन्ति। तत्र अस्माकम् अभीष्ट वाक्यं किमित्युक्ते अदुपदेशात् परं लसार्वधातुकम् अनुदात्तस्वरविशिष्टं भवति इति। इदानीं पचमानः इत्यत्र पच इत्यत्र शप् वर्तते खलु, तत्र शकारे पकारे गते अ इति वर्तते, सः उपदेशावस्थायाम् अकारः अदुपदेशः। तादृश अदुपदेशात् परं लसार्वधातुकम् इत्युक्ते लकारस्य स्थाने जात सार्वधातुकप्रत्ययः शानच् प्रत्ययः आना इति, तस्य अनुदात्तस्वरो भवति। अदुपदेशात् लसार्वधातुकम् अनुदात्तं भवति इत्यनेन पचमानः इत्यत्र शानच् प्रत्ययस्य स्वरो भवति इति स्थितिः। परन्तु तत्र शङ्का का जाता इत्युक्ते आनेमुकु इति सूत्रस्य अदन्ताङ्गस्य मुगागमः स्यात् आनप्रत्यये परे इति अर्थं स्वीकृत्य एकदेशी एवं शङ्कां करोति। पचमान इत्यत्र पच इति अदन्ताङ्गस्य मुगागमो जातः। इदानीम् अदुपदेशात् लसार्वधातुकम् इत्युक्ते अदुपदेशस्य अवयवः न भवति मुगागमः, अंगस्य संबंधी अयं मुगागमः। इदानीम् अदुपदेशात् परं लसार्वधातुकम् इत्युक्ते तत्र मध्ये मुगागमेन व्यवधानं भवति। यदि अदुपदेश संबंधी मुगागमः तदा
व्यवधानं नास्ति इति वक्तुं शक्यते तत्सम्बन्धित्वात्। परन्तु अङ्गसम्बन्धी अयं मुगागमः अस्माकं तु अनुपदेशात् परं लसार्वधातुकम् अपेक्षितं। तथा सति मध्ये मुगागमेन व्यवधानं भवति कथम् इति शङ्किते तत्र अर्थः तथा नास्ति। अङ्गावयवस्य अतः मुगागमः स्यात् आने परे इति तस्य सूत्रस्य अर्थः। अदन्त्राङ्गस्य मुगागमः स्यात् इति न, किन्तु अङ्गावयवस्य अतः मुगागमः स्यात् इत्येव अर्थः। तथा सति इदानीं मुगागमः अकारस्य अवयवो जातः। अदुपदेशभक्तः मुक् तद्ग्रहणेन ग्राहीष्यते इति भाष्यकारेण उक्तं। तथा च अकारस्य अवयवीभूतः मकारः अकारग्रहणेन ग्रहीष्यते, अतः अदुपदेशात् परं लसार्वधातुकम् अस्ति इति कृत्वा अनेन सूत्रेण अनुदात्तस्वरः निस्सन्देहं प्रवर्तते एव इति समाधानम् उक्तम्। इदानीं पश्यतु, यदि वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति भवता कल्प्यते तदा इदानीम् अदुपदेशम् उद्दिश्य विहिते मुगागमे अदुपदेशम् उद्दिश्य विहितः मुगागमः अदुपदेशग्रहणेन ग्रहीष्यते यदागमपरिभाषया इति तत्र उक्तं। न च अत्र वर्णग्रहणे एषा परिभाषा सञ्चारिता, अतः वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति कल्पनं नैव समीचीनं। तथा कल्पने एतद्भाष्य विरोधः भवति। एवं ङमो ह्रस्वादच ङमुन्नित्यम् इति सूत्रस्य ङमन्त पदावयव अचः परस्य ङमः ङमुडागमः स्यात् इति अर्थं स्वीकृत्य कुर्वन्नास्ते इत्यत्र दोषः शङ्कितः एकदेशिना। तत्र कुर्वन् आस्ते इत्यत्र ङमुडागमः भवति। ङमुडागमः कुर्वन् इत्यत्र ङमन्त पदावयव अचः परस्य ङमः, ङमन्त पदावयवस्य ङमः अचः परस्य ङमुट् भवति चेत् कुर्वन् इत्यत्र नकारस्य पूर्वतया अन्यः नकारः आगच्छति, कुर्वन् आस्ते इति भवति। तत्र कुर्वन्नास्ते इत्यत्र अन्तिमनकारः पदान्तनकारः, अतः पदान्तस्य इति सूत्रेण नत्व निषेधः भवति। परन्तु यः पूर्वनकारः वर्तते तस्य तु पदान्तत्वं नास्ति, पदान्तत्वं नास्ति इति कृत्वा तस्य पुनः नत्वं प्राप्नोति इति शङ्का कृता एकदेशिना। तस्य समाधानम् उक्तं, भो यदागमपरिभाषया न केवलम् आगमविशिष्टस्य आगमिबोधकपदेन ग्रहणम् एव बोध्यते इति न, किन्तु आगमे आगमि वृत्तिधर्माः अपि आगमे बोध्यन्ते, अयमप्यर्थः तत्र वर्तते स्वीकार्यः इति तत्र सिद्धान्तिना उच्यते। तत्र आगमि वृत्तिधर्माः केवलम् आगमेपि सम्पाद्यन्ते अनया परिभाषया। तथा च कुर्वन् आस्ते इत्यत्र आगम केवलम् आगमभूते नकारे अपदान्ते नकारे पदान्त नकार वृत्ति पदान्तत्व रूप धर्मः अतिरिष्यते। अतिरिष्यते चेत् आगम नकारोपि पदान्त नकारः भवति, पदान्तस्य इति सूत्रेण नत्व निषेधः भवति, कुर्वन्नास्ते इति रूपं भवति इति तत्र समाधानस्य आशयः। इदानीम् अस्माकम् अपेक्षित अंशः कः इत्युक्ते वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति यदि कल्प्येत तदा कुर्वन् इत्यत्र नकाररूप वर्णम् उद्दिश्य विहिते नुडागमे
పదాంతత్వధర్మ సంపాదనాయ ఏషా పరిభాషా సంచారిత తత్ర తత్ర తాదృశ వర్ణగ్రహణే ఏతాదృశ పరిభాషా సంచారः అయుక్తः ఖలు భవదృష్ట్యా అతः ఏతత్ పరిభాషా ఏతద్ భాష్య విరోధోపి తత్ర భవతి అతः వర్ణగ్రహణే ఏషా పరిభాషా న ప్రవర్తతే ఇతి కల్పనం నోచితం. తథా చ అత్ర యదాగమ పరిభాషా సంబంధి ప్రథమ భాగే కేచన అంశాः అస్మాభిः ఇదాनीम् అవలోకితాः అధీతాः జ్ఞాతాశ్చ ఇతః పరం అనంతరపాఠే ఏతత్ పరిభాషా సంబంధినः అన్యాన్ విషయాన్ జ్ఞాస్యామः. తత్ర తస్యాపి యోజనే సంపూర్ణ పరిభాషాయాः సంబంధినः ये ये विषयाः अत्र परिभाषेन्दुशेखरे प्रतिपादिताः ते सर्वे ज्ञाताः भवन्ति. अत्यन्तम् उपकारिणी सुदीर्घा एषा परिभाषा इति कृत्वा एवं तत्र मध्ये पाठविच्छेदः क्रियते. एतावता उपसंहरामि. अनन्तरपाठे पुनर्मिलामः. तावत् धन्यवादाः.